नमस्ते प्रिय प्रेक्षकाः। अत्र श्री वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगाद् समुद्धृतः 51तमः श्लोकः अहमत्र पठामि। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम्। अथ श्लोकस्य अस्य पदच्छेदः। कर्मजं बुद्धियुक्ताः हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्ति अनामयम्। अथ श्लोकस्य अन्वयः। हि मनीषिणः बुद्धियुक्ताः कर्मजं फलं त्यक्त्वा जन्मबन्धविनिर्मुक्ताः अनामयं पदं गच्छन्ति। अनन्तरं श्लोकस्य सारांशः भवन्तः शृण्वन्तु। हि सुखदुःखादिषु समत्वबुद्धिमन्तः कर्माज्जातफलानि उपेक्ष्य ज्ञानिनः भूत्वा जन्मरूपात् बन्धनात् मुक्ताः सन्तः सर्वोपद्रवदुःखरहिताः भूत्वा विष्णुपदं प्राप्नुवन्ति। धन्यवादः।